सहनाववतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै शान्तिः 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 अम्भस्य पारे भुवनस्य मध्ये नागस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिगुम्भिदमनुप्रविष्टः प्रजापतिश्चरति गर्भे अन्तः यस्मिन्निदगुम् सञ्चवितैति सर्वै यस्मिन् देवा अधिविश्वे निषेदुः तदेव भूतम् तदु भव्यमा इदम् तदक्षरे परमेभ्योऽवन्य येनावृतम् खञ्च दिवम् महीम् च येनादित्यस्तपति तेजसाभ्राजसा च गमन्तः समुद्रे कवयो वयन्ति यदक्षरे परमे प्रजाः यतः प्रसूता जगतः प्रसूतीतो येन जीवान् यतसज्ज भूम्याम् यदोषधीभिः पुरुषान् पशुभिश्च विवेश भूतानि चराचराणि अतः परम् नान्यगणीयसगुम् हि परात् परयन्महतो महान्तम् यदेकमव्यक्तमनन्तरूपम् विश्वम् पुराणम् तमसः परस्तात् तदेव तन्तु सत्यमाहुस्तदेव ब्रह्म परमम् कवीनाम् इष्टापूर्तम् बहुधा जातम् जायमानम् विश्वम् विभर्ति भुवनस्य नाभिः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमाः तदेव शुक्रममृतम् तद्ब्रह्म तदापत्तः प्रजापतिः सर्वे निमेषा जग्निरे विद्युतः पुरुषादधि फलामुहूर्ताष्टाष्टाश्च रात्राश्च सर्वशः अर्धमासामाकारतवः संवत्सरश्च कल्पन्ताम् स आपः प्रदुघे उभे इमे अन्तरिक्षमथो सुवः नैनमूर्ध्वन्नतिर्यम् चन्दमध्ये परिजग्रभते यदस्येषे कश्चन तस्य नाम महत्यशः न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनम् हृदामनीषा मनसाभिक्लुप्तो य एनम् विदुरमृतास्ते भवन्ते अध्यः सम्भूतो हिरण्यगर्भ इत्यष्टौ एष हि देवः प्रतिशोऽनुसर्वाः पूर्वा हि जातः स मुगर्भे अन्तः स विजायमानस्य जनिष्यमाणः प्रत्यङ्मुखात् तिष्ठति विश्वतो मुखः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतः स्वात् संबाहुभ्याम् नमति सम्पदत्रैर्या वा पृथिवी जनयन् देव एकः वेनस्तत्पश्यन् विश्वा भुवनानि विश्वानि यत्र विश्वम् भवत्येकनीलम् यस्मिन्निदगुम् सञ्च विचैकगुंस ओतः प्रोतश्च विभुः प्रजासो ततद्वोचे अमृतन्न विद्वान् गन्धर्वो नाम निहितम् गुहासु त्रीणि पदानि हिता गुहासु यस्तद्वेद सवितुः पितासत् स नो बन्धुर्जनिता स विधाता धामानि वेद भुवनानि विश्वा यत्र देवा अमृतमानशाना स्मृतिये धामान्यभ्येरयन्त परित्यावा पृथिवी यन्ति सत्यः परिलोकान् परिदिशः परिसुवः ऋतस्य तन्तुम् विततम् विधृत्य तदपश्यत्तदभवत् प्रजासु
परेत्य लोकान् परेत्य भूतानि परेत्य ध्रुवाः प्रदिशो दिशश्च प्रजापतिः प्रथमराऋतस्यात्तनात्मानमभितम् बभूव सदसत्पतिमद्भुतम् प्रियमिन्द्रस्य काम्यम् सनिम् मेधामयाशिषम् उत्प्रेप्य स्वजातवेदो भग्नम् निररतिम् मम पशुकृष्टमह्यमावह जीवनम् च दिशो दिशा मानो हि कंसेज्जातवेदो गामश्वम् पुरुषम् जगत् अभिप्रदग्ध आगहि स्त्रिया मा परिपादय पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदग्धिष्ठाय धीमहि तन्नो नारजिगम्भः प्रचोदयात् भास्कराय विद्महे महच्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् सहस्रपरमा देवी शतमूला शताङ्कुरा सर्वकुम्भरतु मे पापम् दूर्वातु स्वप्ननाशने काण्डात् प्ररोहन्ते परुषः परे देवानो दोर्वे प्रतनु सहस्रेण शतेन च या शतेन प्रतनोति सहस्रेण विरोहसे तस्यास्ते देवीष्टके विधेम हविषा वयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा शिरसा धारयिष्यामि रक्षस्व माम् पदे पदे भूमिर्धेन धरणी लोकधारिणी उद्धृता शिवराहेण कृष्णेन शतबाहुना ऋत्विके हन मे पापै यन्मया दुष्कृतम् कृतम् ऋत्विके ब्रह्मदत्तासि काश्यपेनाभिमन्त्रिता ऋत्विके देहि मे पुष्टिम् वयि सर्वम् प्रतिष्ठितम् ऋत्विके प्रतिष्ठिते सर्वम् तन्मे निर्नुतमृत्तिके तया हतेन पापेन गच्छामि परमाम् गतिम् यत इन्द्रभयामहे ततो नो अभयम् गृहे भगवन् सद्भितवदन्नभूतये विद्विषो विमृधो जहि स्वस्तिता विशस्पतिर्वृत्रः विमृधो वशे वृषेन्द्रः पुर एतु न स्वस्तिता अभयङ्करः स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु आपान्तमन्युस्त्रफलप्रभर्माधुरिश्रिमेवाञ्छलमागुम् मृजीषे
सोमो विश्वान्यतसापनाभिनार्वागिन्द्रम् प्रतिमानानि देभुः ब्रह्मज्ञानम् प्रथमम् पुरस्तात्रेमतस्तुरजो वेन आवह स बुद्धिया उपमा अस्य विष्ठात् ततश्चयो निमदतश्च विवः यो न पृथिविभवानृक्षराणि पेशनि यच्छानः शर्म सप्रथाः ब्रह्मद्वारान्दुराधरिगान् मित्रपुष्टान् करीषिणीम् ईश्वरेतुम् सर्वभूतानाम् तामिह बह्वये श्रियम् श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतो विश्वमुखा वै देवाश्छन्दोभिरिमा लोकाननपजय्यमभ्यजयन् महागम् इन्द्रो वज्रबाहुश्चोडशी ब्रह्म यच्छतु स्वस्ति नो मघवाकरोतु हन्तु पाप्मानय्योत्मान् वेष्टि सोमानज्ञस्तरणम् कृणहि ब्रह्मणस्पते तच्छेवन्तय्य औषिधम् शरीरयज्ञलमलम् कुसेदम् तस्मिन् सीदतुजोत्मान् वेष्टि शरणम् पवित्रम् विदतम् पुराणय्येन भूतः सरति दुष्कृतानि तेन पवित्रेण शुद्धेन भूता अतिपाप्मानपरादिन्तरेम सजोषा इन्द्रसकलो मरुद्भिः सोमम् विववृत्रहम् घोरविद्वान् जहि शत्रूकुम् प्रपमृदोऽनुदत्त्वाथा भयम् कृणुहि विश्वतो नः सुमित्राणकापकोषधयस्तन्तु दुर्मित्रात्तस्मै भूयाधुर्योत्मान् वेष्टियम् च भयम् विष्मः आपोहिष्ठामजोऽभुवत्तान पूर्जे दधातना महेरणाय गच्छते यो वः शिवतमोरधस्तस्य भाजयते हनः विशतेरिव मातरः तस्मा अरङ्गमामभोजक्षयाय जिन्वसा आपोधनयथा जनः हिरण्यरङ्गम् वरुणम् प्रपद्ये तीर्थम् मे देहि याचितः यन्मया भुक्तमसाधूनाम् पापेभ्यश्च प्रतिग्रहः यन्मे मनसा वाचा कर्मणा वा दुष्कृतम् कृतम् तन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तु पुनः पुनः नमोऽग्नये सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्यै नमोऽभ्यः यदपान् क्रोरै यदमेभ्यै यदशान्तम् तदपगच्छतात् अप्याशनाददीपानाद्यच्च उग्रात् प्रतिग्रहात् तन्नो वरुणो राजा पाणिनाह्यवमर्षतु सोऽहमपापो विरजो निर्मुक्तो मुक्तकल्पिषः आगत्य पृष्ठमारुह्य गच्छेत् ब्रह्मलोकताम् यश्चाप्स्ववरुणस्त पुनात्वघमर्षणः इमम् मे गङ्गे यमुने सरस्वतिषु तुद्रिस्तोमगुम् सततापरुष्णिया अतिक्रियामरुवृधे वितस्तयाज्येकेये कृत्याकुशोमया ऋतम् च सत्यम् चाभेभ्यात्तपसोऽध्वरायत ततो रात्रिरजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधिकम् वत्सरो अजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशे सूर्याचन्द्रमसो धाता यथा पूर्वमकल्पयत् दिवम् च पृथिवीम् चान्तरिक्षमथो सुवः यत्पृथिव्यागुम् रजस्वमान्तरिक्षे विरोदसी इमागिस्तदापो वरुणः पुनात्वघमर्षणः पुनन्तु वसवः पुनातु वरुणः पुनात्वघमर्षणः एष भूतस्य मध्ये भुवनस्य गोप्ता एष पुण्यकृताल्लोकानेष मृत्योर्हिरण्मयम्
या वा पृथिव्योर्हिरण्मयगुम् सग्निश्रितगुम् सुवः स नः सुवत्सरुम् विशाधि आर्द्रम् ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहम् माम् जुहोमि स्वाहा अकार्यकार्यवकीर्णे स्वेनो भ्रूणः गुरुतल्पगः वरुणोपामघमर्षणस्तस्मात् स्वापात्रमुच्यते रजो भूमिस्तवागुम् रोदयस्व प्रवदन्ति धीराः आक्रान् समुद्रः प्रथमे विधर्मम् जनयन् प्रजा भुवनस्य राजा वृषा पवित्रे अधिदानो अव्ये बृहत्तमो वावृधे सुबान इन्दुः जातवेदसे सुनवामसो ममराते यतो निदहाति वेदः सनः परिषदति दुर्गाणि विश्वानावेव सिन्धन्तु ऋतात्यग्निः तावग्निवर्णात् तपसाद्वदन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीकुम् शरणमहम् प्रपद्ये करदे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ऊश्च पृथ्वे बहुलान उर्वे भवातो काजतनयाय शय्योः विश्वानि नो दुर्गः जातवेदस्सिन्धुन्दनावादुरितातिपर्षे अग्ने अत्रिवन्मनसा गृणानो अस्माकम् दोऽभ्यपितातनूना प्रदादितगुम् सहमानमुग्रमग्निगुम् भुवेम परमात्मधत्तात् सनः परिषदति दुर्गाणि विश्वाक्षावद्देवो अतिदुरिताप्यग्निः रत्नोषिकमेत्यो अध्वरेषु सनाच्च होतानव्यष्टसत्से स्वान्ताग्ने तनुवन् विप्रयस्वात्मभ्यम् च सौभगमायजस्व स्वभिर्विष्टमयुजो निषिक्तन्तवेन्द्रविष्टोरनुसङ्करेम नाकस्य पृष्ठमभिसंवसानो वैष्णवेन्लोक इह मादयन्ताम् भूरन्नभक्तजे पृथिव्ये स्वाहा भुवोन्नम् वाजवेऽन्तरिक्षाय स्वाहा सुवरन्नमादित्याय स्वाहा भूर्भुवस्तु वरन्नम् तन्नमसे दिभ्यः स्वाहा नमो देवेभ्यः स्वधाभ्यो भूर्भुवस्तु वरन्नमो भूरक्तये पृथिव्ये स्वाहा भुवो वाजवेऽन्तरिक्षाय स्वाहा सुवरादित्याय दिवे स्वाहा भूर्भुवस्तु वश्चन्द्रमसे दिभ्यः स्वाहा नमो देवेभ्यः स्वधाभ्यो भूर्भुवस्तु वरग्नवो भूरग्नये च पृथिव्ये च महते तत्स्वाहा भुवो वाजवेतान्तरिक्षाय च महते तत्स्वाहा सुवरादित्याय च दिवे च महते तत्स्वाहा भूर्भुवस्तु वश्चन्द्रमसे च नक्षत्रेभ्यश्च दिग्भ्यश्च महते तत्स्वाहा नमो देवेभ्यः स्वधाभ्यो भूर्भुवस्तु वर्महरो पाहि नो अग्नयेन ते स्वाहा पाहि नो विश्वमेधते स्वाहा यज्ञम् पाहि विभावतो स्वाहा सर्वम् पाहि शतक्रतो स्वाहा पाहि नो अग्नयेकया पाह्युरद्वितीयया पाह्योर्जम् तृतीयया पाहि गेभ्यश्च दशभिर्वदो स्वाहा यश्चन्दता वृषभ विश्वलोपश्चन्दोभ्यश्चन्दागत्या विवेश स चाकुम् विक्यः पुरोवाचापनिषदिन्द्रो ज्येष्ठ इन्द्रियाय ऋषिभ्यो नमो देवेभ्यः स्वधाभ्यो भूर्भुवस्तु वश्चन्दवो
नमो ब्रह्मणे धारणम् मे अश्वनिराकरणम् धारयिता कर्णया श्रुतम् माच्योढम् ममामुष्य तन्तपः सत्यम् तपः श्रुतम् तपः शान्तम् तपोदमस्तपः शमस्तपोदानम् तपो यज्ञम् तपोभोद्भवस्वरब्रह्मैतदुपास्यैतत्तपः यथा वृक्षस्य सम्पुष्पितस्य दूरात् गन्धो वा एवम् पुण्यस्य कर्मणो दूरात् गन्धो वा यथादिधारान् कस्येव हितामवक्रामे यद्युमे हवा विश्वयिष्यामि वदिष्यामीत्येवममृतादात्मानम् जुगुप्सेत् कारणीयान् महतो महीयानात्मा गुहायान् अवक्रतुम् पश्यति वेदशोको धातुः प्रसादान् महिमानमीशम् सप्त प्राणाः प्रभवन्ति तस्मात् सप्तात्रिषः समिधः सप्त जिह्वाः सप्त इमे लोकायेषु चरन्ति प्राणा गुहाजयान् निहिताः सप्त सप्त अतः समुद्रा गिरयश्च सर्वेऽस्मात् छन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वा ओषधयो रसाश्चयेनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानाम् पदवेः कवीनामृषर्विप्राणाम् महिषामृगाणाम् श्येनो गृध्राणागस्पतिर्वनानागम् सोमः पवित्रमत्येतिरेभन् अजामेकाल्लोहितशुक्लकृष्णाम् बह्वीम् प्रजाम् जनयन्ति गुंसरूपाम् अजोह्येको जुषमाणो नुषेते जहात्येनाम् भुक्तभोगामजोऽन्यः अगन्धश्चुतिषत्पसुरन्दरिक्षसद्धोतावेतिशततिथिर्दुरोणसत् वृषत्वरसदसत्यो भगदस्यागोचारतजात्रिजारतम् बृहत् घृतम् विमिक्षिरे घृतमस्य योनिर्घृते श्रितो घृतमुपस्य धाम अनुष्वधमावहमादयस्वस्ताः घृतम् वृषभवक्षिहव्यम् समुद्रादोर्मिर्मधुमागुम् उदारदुपागुम् शुनासममृतत्वमानटे घृतस्य नाम गुह्यम् यतस्ति जिह्वा देवानाममृतस्य नाभिः वयम् नाम प्रब्रवामा घृतेनास्मिन् यज्ञे धारयामा नमोभिः उपब्रह्मा दृढवच्छस्यमानम् ऋतुशृङ्गोऽवमीद्गौर एतत् चत्वारि शृङ्गात्रयो अस्य पादाद्वे शीर्षे सप्तहस्तादो अस्य त्रिधा बद्धो वृषभो लोलवेति महो देवो मर्त्यागुम् आविवेश त्रिधा हितम् मणिभिर्गुह्यमानम् रविदेवादो घृतमन्वविन्दन् इन्द्र एकगुम् सूर्य एकम् गजानवेनादेकव्यस्वधया निष्ठदक्षुः यो देवानाम् प्रथमम् पुरस्ताद्विश्वादयो रुद्रो महर्षिः हिरण्यगर्भम् पश्य न जायमानपुंसनो देवः शुभयात् प्रत्यासियुरक्तो यस्मात् परम् नापरमस्ति किञ्चिद्यस्मान्नाणेयो न ज्रायोऽस्ति कश्चित् वृक्ष इव स्तब्धो दिवितिष्ठत्येकस्तेनेदम् पूर्णम् पुरुषेण सर्वम् न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाकम् निहितम् गुहायाम् विभ्राजते तस्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः संज्ञागयोगाभ्युतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृतात् परिमुच्यन्ति सर्वे वक्रम् विपापम् परमेष्मभूतम् यत्पुण्डरीकम् पुरमध्यसख्यस्थम् तत्रापि वक्रम् गगनम् विजोगस्तद्विनियतन्तस्तदुपाधितव्यम् यो वेदादोस्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः
तस्य प्रकृतिलीनस्य यः परः स महेश्वरः सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमाम् नित्यम् विश्वम् नारायणगुम् हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्याप्तेश्वरगुम् शाश्वतगुम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्मतत्त्वम् नारायणः परः नारायणपरो ध्याताध्यानम् नारायणः परः यच्च किञ्चिज्जगत्सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिष्टतत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् च विदुम् समुद्रेऽन्तम् विश्वशम्भुवम् पद्मकोशप्रतीकाशकम् हृदयम् चाप्यधोमुखम् अधो निश्चापि तस्यान्तेनाभ्यामुपरितिष्ठति द्वारमालापुरम् भाति विश्वस्यायतनम् महत् सन्ततगुम् शिलाभित्तुलम्बत्याकोशसन्निभम् तस्यान्ते दुशिरगुम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाच्यर्विश्वतोमुखः सोऽग्रभुक्तिभजम् तिष्ठन्नाहारमजगः कविः तिर्यगोर्ध्वमदश्चारीरश्मयस्तस्य सन्तता सन्तापयति त्वम् देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अनीयोद्ध्वाव्यवस्थितः नीलतो यदमध्यस्थाद्दिक्तुल्लेखे वभास्वरा नीवारशोकवत्तन्वी पीताभास्वप्यणोपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म सचिवस्तः हरित्रेन्द्रस्वोऽक्षरः परमस्वराट् आदित्यो वा एष एतन्मण्डलम् तपसि तत्प्रसारितस्तदृचामण्डलगुम् सरचाम् लोकोऽथय एष एतस्मिन्मण्डलेऽप्यर्देप्यते तानि सामानि साम्नान् लोकोऽथय एष एतस्मिन्मण्डलेऽस्तिषि पुरुषस्तानि यजोगुंसि तयजुषाण्डलगुम् यजुषान् लोकः ैव विद्यातपति य एषोऽन्तरादित्ये हिरण्मयः पुरुषः आदित्यो वै तेज ओजो बलै यशश्चक्षुश्रोत्रमात्मानमन्यर्मदर्मृत्युः सत्यो मित्रो वायुराकाशः प्राणो कपालः कः किङ्कन्दः सत्यमन्नममृतो जीवो विश्वः कथमस्वयम्भुः ब्रह्मैतदमृत पुरुष एष भूतानामधिपतिर्ब्रह्मणस्तायुज्यगुम् लोकतामाप्नोत्येतासामेव देवतानागुम् सायुज्यगुम् साष्टितागुम् समानलोकतामाप्नोति य एवम् वेदेत्युपनिषत् निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः
एतत्सोमस्य सूर्यस्य सर्वलिङ्गग्रस्थापयति पाणिमन्त्रम् पवित्रम् सत्यो जातम् प्रपद्यामि सत्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व माम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वजर्वेभ्यो नमस्ते अस्तु रुद्रलोपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतय उमापतये पशुपतये नमो नमः ऋतकम् सत्यम्बरम् ब्रह्मपुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्रस्तन्महा नमो नमः विश्वम् भूतम् भुवनम् चित्रम् बहुधा जातम् जायमानम् च यत् सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तद्रुद्राय प्रदेतसे मेढुष्टमागतव्यसे भोगे मदन्तमगुम् हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु यस्य वैकङ्गत्यग्निहोत्रहवणी भवति प्रत्येवास्याहुतयस्तिष्ठन्त्यथो प्रतिष्ठित्यै रुणुष्व पाद इति पञ्च अदितिर्देवा गन्धर्वा मनुष्याः पितरो सुरास्तेजागुम् सर्वभूतानाम् माता मेदिनी महता मही सावित्री गायत्री जगत्युर्वे पृच्छे बहुलाश्वभूता कतमा काया सा सत्येत्यमृतेति वसिष्ठः आपो वा इदगुम् सर्वम् विश्वाभूतान्यापः प्राणा वा आपः पशव आपोऽन्नमापोऽमृतमापः सम्राडापो विराडापः स्वराडापश्छन्दागस्यापो ज्योतिषिष्यापो यजोगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्तु वराप ओम् आपः पुनन्तु पृथिवीम् पृथिवी पूता पुनातु माम् पुनन्तु ब्रह्मणस्पतिर्ब्रह्म पूता पुनातु माम् यदुच्छिष्टमभोज्यय्यत्वा दुश्चरितम् मम सर्वम् पुनन्तु मामापो सदान्त प्रतिग्रहभ्यः स्वाहा अर्दिश्च मामन्युश्च मन्युपदयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यदन्धा पापमकार्षम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण जिष्णा अहस्तदवलुम्बतो यत्किञ्च दुरितम् मयि इदमहम् माममृतयोनौ सत्ये ज्योतिषि जुहोमि स्वाहा सूर्यश्च मामन्युश्च मन्युपदयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम् यत्रात्रया पापमकार्षम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण जिष्णा रात्रिस्तदवलुम्बतो यत्किञ्च दुरितम् मयि इदमहम् माममृतयोनौ
सूर्ये ज्योतिषि जुहोमि स्वाहा ओमित्येकाक्षरम् ब्रह्म अग्निर्देवता ब्रह्म इत्यार्षम् गायत्रम् छन्दम् परमात्मम् स्वरूपम् सायुज्यम् विनियोगम् आयातु वरदा देवी अक्षरम् ब्रह्म संविदम् गायत्रीम् छन्दसाम् आवेदम् ब्रह्म जुषस्व मे यदन्धात् कुरुते पापम् तदन्धात् प्रतिमुच्यते रुद्रात्र्यात् कुरुते पापम् रुद्रात्र्यात् प्रतिमुच्यते सर्ववर्णे महादेवि सन्ध्या विद्ये सरस्वती ओजोऽसि सहोऽसि बलमसि भ्राजोऽसि देवानाम् ध्यामनामासि विश्वमसि विश्वायुः सर्वमसि सर्वायुरभिभूरो गायत्रीमावाहयामि सावित्रीमावाहयामि आवाहयामि छन्दऋषीनावाहयामि श्रियमावाहयामि गायत्र्या छन्दो विश्वामित्रऋषिस्तविता देवताग्निर्मुखम् ब्रह्माचिरो विष्णुर्हृदयगुम् रुद्रशिखा प्राणापानव्यानोदानसमानासप्राणा श्वेतवर्णा साङ्ख्याजनसदोत्रा गायत्री चतुर्विंशत्यक्षरा त्रिपादाक्षिः पञ्चशीर्षोपनयने विनियोग ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवस्वरम् उत्तमे शिखरे जाते भूम्याम् पर्वतमूर्ध्वने ब्राह्मणेभ्योऽभ्यनुज्ञाता गच्छदेवि यथा सुखम् स्तुता मया वरदा वेदमाता प्रचोदयन्ते पवने द्विजाता आयुः पृथिव्याम् रविणम् ब्रह्मवर्चसम् रक्ष्यम् दत्त्वा प्रजातुम् ब्रह्मलोकम् घृणिः सूर्यादित्यो न प्रभावास्त्यक्षरम् मघक्षरम् दिवग्रसम् सत्यम् वेदग्रसमापो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवस्सुवरो ब्रह्मवेतु माम् मधुमेतु माम् ब्रह्ममेव मधुमेतु माम् यास्ते सोमप्रजावत्सोऽभितो अहम् दुष्वत्सहम् दुरुष्यः यास्ते सोमप्राणागस्ताञ्जुहोमि ऋतवर्णमयादिदम् ब्राह्मणाय दद्यात् ब्रह्महत्याम् वा एते घ्नन्ते ये ब्राह्मणास्ति सुवर्णम् पठन्ते ते सोमम् प्राप्नुवन्ते आसहस्रात् पङ्क्तिम् पुनन्ते ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अस्यानो देवसमिदः प्रजावत्सावे सौभगम् परादुष्वक्रियगम् सुवा विश्वानि देवसवितर्दुरितानि परासुवा यद्भद्रम् तन्महासुवा मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वेर्नः सन्तोषधेः मधुनक्रमुदोषधि मधुमत्पार्थिवगुम् व्रजः मधुद्यौरस्तु नः पिता मधुमाम् नोमनस्तदिर्मधुमागुम् वस्तु सूर्यः माध्वेर्गावो भवन्तु नः य इमम् ऋतुवर्णमयाचितम् ब्राह्मणाय दद्यात् नोणहत्या वा एते घ्नन्ते ये ब्राह्मणास्य सुवर्णम् पठन्ते ते सोमम् प्राप्नुवन्ते
आसहस्रात् पङ्क्तिम् पुनन्ते ब्रह्ममेधवा मधुमेधवा ब्रह्ममेव मधुमेधवा ब्रह्मादेवानाम् तदवेः कवीनाम् ऋषिर्विप्राणाम् मृगाणाम् येनोग्रध्राणागस्पतिर्वनानागुम् सोमः पवित्रमत्येतिरेभन् अगन्धश्चुतिषत्पतुरन्तरिक्षसत्सोतावेदिशततिथिर्दुरोणसत् ऋषत्वरसदृतसत्योमसदप्यागोजारतजा अद्रिजारतम् बृहत् ऋचेत्वा ऋचेत्वा समित्स्रवन्ति सरितो नधेना अन्तर्हृता मनसा पूजमानाः घृतस्य धारा अभिजागशीमि हिरण्ययो वेतसो मध्य आसाम् तस्मिन् सुपर्णो मधुकृत्कुलादे भजन्नास्ते मधुदेवताभ्यः तस्यासते हरयः सप्ततीरे स्वधान्नुहाना अमृतस्य धाराम् य इदम् त्रिसुपर्णमयादितम् ब्राह्मणाय दद्यात् वीरहत्याम् वा एते घ्नन्ति ये ब्राह्मणाः त्रिसुपर्णम् पठन्ति ते सोमम् प्राप्नुवन्ति आसहस्रात् पङ्क्तिम् पुनन्ति मेधा देवी जुषमाणान आगात् विश्वादे भद्रासुमनस्यमाना त्वया जुष्टानुदमाना दुरुक्तान् बृहस्पदेव विदधे सुवीराः त्वया जुष्टऋषिर्भवति देवि त्वया ब्रह्मागतश्चेरुतत्वया त्वया जुष्टश्चित्रम् विन्दते वसुसानो जुषस्पत्रविणो न मेधे मेधाम् इन्द्रो ददातु मेधाम् देवी सरस्वती मेधाम् मे अश्विना उभावा धत्ताम् पुष्करस्रजा अप्सरासु जजा मेधा गन्धर्वेषु च जन्मनः दैवीम् मेधा सरस्वती सामाम् मेधाभिर्दुषतागस्वाहा आमाम् मेधा गुणभिर्विश्वलोपा हिरण्यवर्णा जगतेजगम्या भूर्जस्पते पयसा बिम्बमाना सामान् मेधा सुप्रतीकाजुषन्ताम् मयि मेधाम् मयि प्रजाम् मयि अग्निस्तेजो दधातु मयि मेधाम् मयि प्रजाम् मयीन्द्र इन्द्रियम् दधातु मयि मेधाम् मयि प्रजाम् मयि सूर्यो भ्राजो दधातु अभयेन मृत्युरमृतम् न आगन्वैव स्वतो न अभयम् कृणोतु वर्णम् वनस्पतेरिवाभिनश्येयतागुम् रजस्तजताम् नश्वजीपतिः परम् मृत्यो अनुपरेहि पन्थायस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते प्रवीमिमानः प्रजागुम् वीरिशोमोदवीरान् वादम् प्राणम् मनसान्वारभामहे प्रजापतीयो भुवनस्य गोपाः सदामृत्योऽस्त्रायताम् पात्वगुंहसोज्योज्जीवादरामहीमहे अमुत्रभूयादधयत्यमत्य बृहस्पते अभिजत्तेरमुञ्जः प्रत्योहतामश्विना मृत्युमस्माद्देवानामग्नेभिषजाजतीभिः हरिगुम् हरम् समनयन्ति देवा विश्वत्येजानम् ऋषभम् मतीनाम् ब्रह्मकरोपमनमेदमागादजनम् मा विवधेर्विक्रमस्वा शल्कैरग्निविन्धान उभौ लोकौ सनेमहम् उभयोर्लोकयोररुध्वादिमृत्युन्तराम्यहम् माचिदो मृत्यो मावधेर्मा मे बलम् विवृहो मा प्रमोषीः
प्रजाम् मामेरीरिष आयुरुग्रनृतक्षगन्त्वा हविषा विधेम मानो महान्तमुतमान अर्भकम् मान उक्षन्तमुतमान उक्षितम् मानो बधेः पितरम् मोतमातरम् क्रियामानस्तनुवोरुत्तरेरिषः मानस्तोके तनये मान आयुषि मानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधेर्हविष्मन्तो नमसा विधेमते प्रजापतेन त्वदेतान्यन्यो विश्वजातानि परिता बभूव यत्कामास्तेजोमस्तन्नो अस्तु वयज्ञस्यामपतयोरयेणाम् स्वस्तिना विशस्पतिर्वृत्रः विमृधो वशे सुषेण्यः पुन एतुनः स्वस्ति वा अभयङ्करः त्र्यम्बकै यजामहे सुगन्धिम् पुष्टिवर्धनम् गुरुवारुकमिव बन्धनाम् मृत्योर्मुक्षेयमामृतात् ये ते सहस्रमयुतम् वाचामृत्योमत्याजहन्तवे तान् यज्ञस्य मायया दुर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा तेन सोभजनमसि स्वाहा मनुष्यकृतस्तेन सोभजनमसि स्वाहा पितृकृतस्तेन सोभजनमसि स्वाहा आत्मकृतस्तेन सोभजनमसि स्वाहा अन्यकृतस्तेन सोभजनमसि स्वाहा अस्मत्कृतस्तेन सोभजनमसि स्वाहा यद्रिवाचनक्तन्तेनश्च कृमतस्याभजनमसि स्वाहा यत्प्रबन्धश्च जाग्रतस्तेनश्च कृमतस्याभजनमसि स्वाहा यत्सुषुप्तश्च जाग्रतस्तेनश्च कृमतस्याभजनमसि स्वाहा यद्वित्वागन्धश्चावित्वागन्धश्चेनश्च कृमतस्याभजनमसि स्वाहा येन सो वयजनमसि स्वाहा यत्त्वो देवाश्च कृमजिह्वया गुरुमनसो वा प्रयुते देवहेडनम् अरावाजो न अभिदुज्जुनायते तस्मिन् तदेनो वसवो निधेतन स्वाहा कामोकारशेन्नमो नमः कामोकारशेत् कामः करोति नाहम् करोमि कामः कर्ता नाहम् कामः कारयिता नाहम् कारयिता ईशते कामकामाय स्वाहा मन्युरकारशेन्नमो नमः मन्युरकारशेन्मन्युः करोति नाहम् करोमि मन्युः कर्ता मन्युः कारयिता नाहम् कारयिता ईशते मन्यो मन्यवे स्वाहा तिलाञ्जुहोमि सरसा कुन्दविष्टान् गन्धारममचित्तेन बन्धु स्वाहा गावो हिरण्यम् धनमन्नपानकम् सर्वेषामिश्रियै स्वाहा श्रियम् च लक्ष्मीम् च पुष्टिम् च कीर्तिम् चारण्यताम् ब्रह्मण्यम् बहुपुत्रताम् श्रद्धामेधे प्रजाः संवदतु स्वाहा तिलाः कृष्णाः तिलाः श्वेताः तिलाः सौम्यावशानुगाः तिलाः पुनन्तु मे पापै यत्किञ्चित् दुरितम् मयि स्वाहा चोरस्यान्नवश्राद्धम् ब्रह्मः गुरुकल्पकः गोस्तेजकुङ्कुलापालम् भ्रूणहत्यातिलाशान्तिकम् शमयन्तु स्वाहा श्रीश्च लक्ष्मीश्च पुष्टीश्च कीर्तिम् चारण्यताम् ब्रह्मण्यम् बहुपुत्रताम् श्रद्धामेधे प्रज्ञातु जातवेदत्रम् ददातु स्वाहा
दानापानव्यानोदानसमानामे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासभ्य स्वाहा वाङ्मनश्चक्षुश्रोत्रजिह्वाघ्राणरेतो बुद्ध्यागोतिः सङ्कल्पा मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासभ्य स्वाहा त्वत्कर्मवागुम् तरुधिरमेदो मज्जास्तायवोऽस्थीनि मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासभ्य स्वाहा चिरः पाणिपादपार्श्वपृष्ठोरोदरजङ्घशिष्टोपस्थपायवो मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासभ्य स्वाहा उत्तिष्ठपुरुषहरितपिङ्गललोहिताख्यदेहि देहि ददापयिता मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासभ्य स्वाहा पृथिव्यापस्तेजो वायुराकाशा मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासभ्य स्वाहा शब्दस्पर्शरूपरसगन्धा मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासभ्य स्वाहा मनोवाक्काय कर्माणि मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासभ्य स्वाहा अव्यक्तभावैरहङ्कारैर्ज्योतिरहम् विरजाविपाप्मा भूयासभ्य स्वाहा आत्मा मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासभ्य स्वाहा अन्तरात्मा मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासभ्य स्वाहा परमात्मा मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासभ्य स्वाहा शुभे स्वाहा शुक्रिवासाय स्वाहा निमित्ते स्वाहा शुक्रिधानाय स्वाहा अशोकाय स्वाहा शुक्तिपासामलम् ज्येष्ठावलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान् निर्णुतमे पाप्पानभ्य स्वाहा अन्नमय प्राणमय मनोमय विज्ञानमयमानन्दमयमात्मा मे शुध्यन्ताम् ज्योतिरहम् विरजाविपाप्मा भूयासभ्य स्वाहा अग्नये स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा ध्रुवाय भौमाय स्वाहा ध्रुवक्षितये स्वाहा अक्षदक्षितये स्वाहा अग्नये स्पृष्टकृते स्वाहा धर्माय स्वाहा अधर्माय स्वाहा अभ्य स्वाहा ओषधिवनस्पतिभ्यः स्वाहा वक्षो देवजनेभ्यः स्वाहा दृश्याभ्यः स्वाहा अवसानेभ्यः स्वाहा अवसानपतिभ्यः स्वाहा सर्वभूतेभ्यः स्वाहा कामाय स्वाहा अन्तरिक्षाय स्वाहा यदेजति जगति यत्करेष्टति नाम्नो भागोऽयम् नाम्ने स्वाहा पृथिव्यै स्वाहा अन्तरिक्षाय स्वाहा दिवे स्वाहा सूर्याय स्वाहा चन्द्रमसे स्वाहा नक्षत्रेभ्यः स्वाहा इन्द्राय स्वाहा बृहस्पतये स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा स्वधा पितृभ्यः स्वाहा नमो रुद्राय पशुपतये स्वाहा देवेभ्यः स्वाहा पितृभ्यः स्वधास्तु भूतेभ्यो नमः मनुष्येभ्यो हन्ता प्रजापतये स्वाहा परमेष्ठिने स्वाहा
यथा कोपश्शतधारः अक्षितः एवामे अस्तु धान्यगुम् सहस्रधारमक्षितम् धनधान्ये स्वाहा ये भूता प्रचरन्ति दिवानक्तम् बलिमिच्छन्तो विदुदस्य प्रेष्याः तेभ्यो बलिम् पुष्टिकामो हरामि मयि पुष्टिम् पुष्टिपतिर्दधातु स्वाहा ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायाम् विश्वमूर्तिषु मय्यत्वम् अषट्कारत्वमिन्द्रत्वम् रुद्रत्वम् विष्णुस्त्वम् ब्रह्मत्वम् प्रजापतिः त्वन्तदापापो ज्योतेन सोऽमृतम् ब्रह्मभोर्भुवस्तु वरो श्रद्धायाम् प्राणे निविष्टोऽमृतम् जुहोमि श्रद्धायामपाने निविष्टोऽमृतम् जुहोमि श्रद्धायाम् ज्ञाने निविष्टोऽमृतम् जुहोमि श्रद्धायामुदाने निविष्टोऽमृतम् जुहोमि श्रद्धायागुन्दमाने निविष्टोऽमृतम् जुहोमि ब्रह्मणि व आत्मामृतत्वाय अमृतोपस्तरणमसि श्रद्धायाम् प्राणे निविष्टोऽमृतम् जुहोमि शिवो मा विषाप्रदाहाय प्राणाय स्वाहा श्रद्धायामपाने निविष्टोऽमृतम् जुहोमि शिवो मा विषाप्रदाहाय अपानाय स्वाहा श्रद्धायाम् ज्ञाने निविष्टोऽमृतम् जुहोमि शिवो मा विषाप्रदाहाय ज्ञानाय स्वाहा श्रद्धायामुदाने निविष्टोऽमृतम् जुहोमि शिवो मा विषाप्रदाहाय उदानाय स्वाहा श्रद्धायागुन्तमाने निविष्टोऽमृतम् जुहोमि शिवो मा विषाप्रदाहाय समानाय स्वाहा ब्रह्मणि म आत्मामृतत्वाय अमृतः विधानमसि श्रद्धायाम् प्राणे निविश्यामृतगुम्भुतम् प्राणमन्नेनाप्यायस्व श्रद्धायामपाने निविश्यामृतगुम्भुतम् अपानमन्नेनाप्यायस्व श्रद्धायाम् ज्ञाने निविश्यामृतगुम्भुतम् ज्ञानमन्नेनाप्यायस्व श्रद्धायामुदाने निविश्यामृतगुम्भुतम् उदानमन्नेनाप्यायस्व श्रद्धायागुन्दमाने निविश्यामृतगुम्भुतम् समानमन्नेनाप्यायस्व अङ्गुष्ठमात्रः पुरुषोऽङ्गुष्ठम् दशमाश्रितः ईशत्सर्वस्य जगतः प्रभुः प्रीणाति विश्वभुक् वाङ्म आसन् रसोः प्राणः अक्षोश्चक्षुः कर्णयोः श्रोत्रम् बाहुवोर्बलम् पूर्वोरोजः अरिष्टा विश्वान्यङ्गानि तनोः अनुगामे सह नमस्ते अस्तु मामाहि गुन्देः वयस्तु पर्णा उपसेदुरिन्द्रम् प्रियमेधा ऋषयो नाधमानाः अपध्वान्तमोर्नुहि पूर्थिचक्षुर्मुग्धत्वान् विभजेव बद्धान् प्राणानाम् ग्रन्थिरतिरुद्रामाभिशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि त्वमग्नेत्वभित्तमाशुषुक्षणित्वभद्रत्वमश्मनस्वरे त्वम्बनेभ्यः त्वमोषधेभ्यः तन्नृणान्द्रपते जायसे शुचिः शिवेन मे सन्तिष्ठस्त्वद्योनेन मे सन्तिष्ठस्त्वसुभूतेन मे सन्तिष्ठस्त्व ब्रह्मवत्सदेन मे सन्तिष्ठस्त्व यज्ञस्यर्थिमनुसन्तिष्ठस्त्वोपते यज्ञ नम उपते नमः
सत्यम् परम् परगुम् सत्यगुम् सत्येन न सुवर्गाल्लोकाच्यवन्ते सदागुम् हि सत्यम् तस्मात् सत्ये रमन्ते तप इति नानशनात् परं यद्धि परम् तपस्तद्दुर्धर्षम् तद्दुराधर्षम् तस्मात् तपसि रमन्ते तम इति नियतम् ब्रह्मचारिणस्तस्मात्तमे रमन्ते शम इत्यरण्ये तस्माच्छमे रमन्ते दानमिति सर्वाणि भूतानि प्रशगुंसन्ति दुष्करम् तस्मात् दाने रमन्ते धर्म इति धर्मेण सर्वमिदम् धर्मान्नाति दुष्करम् तस्मात् धर्मे रमन्ते प्रजन इति भूयागुम् तस्मात् भूयिष्ठा प्रजायन्ते तस्मात् भूयिष्ठा प्रजनने तेऽग्नय इत्याह तस्मादग्नय आधातव्या अग्निहोत्रमित्याह तस्मादग्निहोत्रे रमन्ते यज्ञो हि देवास्तस्मात् यज्ञे रमन्ते विद्वागुम् तस्मात् विद्वागुम् एव मानसे रमन्ते स इति ब्रह्मा ब्रह्मा हि परः परो हि ब्रह्मा एतान्यवराणि परागुम् विन्यास एवाच्चरेत यज्ञ एवम् वेदेत्युपनिषत् राजापत्यो हारुणिः सुपर्णेयः प्रजापतिम् वितरमुपससार किम् भगवन्तः परमम् वदन्तीति तस्मै प्रोवाच सत्येन वाजुरावाति सत्येनादित्यो रोचते दिवि सत्यम् वाचः प्रतिष्ठा सत्ये सर्वम् प्रतिष्ठितम् तस्मात् सत्यम् वदन्ति तपसा देवा देवतावग्रहाजम् तपसर्षयस्तु वरन्वविन्दम् तपसा प्रणुदामारागेस्तपसि सर्वम् प्रतिष्ठितम् तस्मात्तपः परमम् वदन्ति तमेन दान्ताः शिल्पिषमवधून्वन्ति तमेन ब्रह्मचारिणः सुवरगच्छन्दमभूतानाम् दुराधर्षन्तमे सर्वम् प्रतिष्ठितम् तस्मात्तमः परमम् वदन्ति शमेन शान्ताः शिवमाचरन्ति शमेन नागम् शमो भूतानाम् दुराधर्षन्तमे सर्वम् प्रतिष्ठितम् तस्माच्छमः परमम् वदन्ति दानै यज्ञानाम् परोधम् दक्षिणा दातारकम् सर्वभूतान्युपजीवन्ति दानेनारातेरपानुदन्तदानेन स्पृशन्तो मित्रा भवन्ति दाने प्रतिष्ठितम् तस्मात् दानम् परमम् वदन्ति धर्मो विश्वस्य जगतः प्रतिष्ठा लोके धर्मिष्ठम् प्रजा उपदर्पन्ति धर्मेण पापमपनुदति सर्वम् प्रतिष्ठितम् तस्मात् धर्मम् परमम् वदन्ति प्रजननम् वै प्रतिष्ठा साधु प्रजायात् तन्तुम् तन्वानः पितृणाम नृणो भवति तदेव तस्या तस्मात् प्रजननम् परमम् वदन्त्यग्नयो वै त्रये विद्यादेवयानः पन्थार्ह पत्यरिपृथिवेरधन्तरमन्वार्यवचनै यजुरन्तरिक्षम् वामदेव्यमाहवने यः सावसुवर्गो
बृहत्तस्मादग्नीन् परमम् वदन्त्यग्निहोत्रगम् सायम् प्रातर्ग्रहाणाम् निष्कृतिस्पृष्टगम् दोहदैरत्रक्रतूनाम् रायणगुम् वर्गस्य लोकस्य ज्योतिस्तस्मादग्निहोत्रम् परमम् वदन्ति यज्ञमिति यज्ञेन हि देवादिवम् गतानुगन्धयज्ञेनद्विषन्तो मित्रा भवन्ति यज्ञे सर्वम् प्रतिष्ठितम् तस्माद्यज्ञम् परमम् वदन्ति मानसम् वै प्राजापत्यम् पवित्रम् मानसेन मनसा साधु पश्यति मानसा ऋषय प्रजा मानसे सर्वम् प्रतिष्ठितम् तस्मान्मानसम् परमम् वदन्ति न्यास मनीषिणो ब्रह्माणम् ब्रह्मा विश्वः कथमस्वयम्भुः प्रजापतिः संवत्सरमिति संवत्सरो सावादित्यो य एष आदित्ये पुरुषस्य परमेष्ठे ब्रह्मात्मायाभिरादित्यस्तपतिरश्मिभिस्ताभिः पर्जन्यो वर्षति पर्जन्येनौषधि वनस्पतयः प्रजायन्त ओषधि वनस्पतिभिरन्नम् भवत्यन्नेन प्राणाः प्राणैर्बलम् बलेन तपस्तपसा श्रद्धा श्रद्धया मेधा मेधया मनीषा मनीषया मनो मनसा शान्तिः शान्त्यादित्यम् चित्तेन स्मृतिग्रस्मृत्यात्मा रज्ञस्मारेण विज्ञानम् विज्ञानेनात्मानम् वेदयति तस्मादन्नन्ददन् सर्वाण्येतानि ददात्यन्नात् प्राणा भवन्ति भूतानाम् प्राणैर्मनो मनसश्च विज्ञानम् विज्ञानादानन्दो ब्रह्मयोनिस्तवा एष पुरुषः पञ्चधा पञ्चात्मा येन सर्वमिदम् लोकम् पृथिवी चान्तरिक्षम् चद्योश्च दिशश्चावान्तरदिशाश्च सर्वै सर्वमिदम् जगत्स सबोधगुम् भव्यम् जिज्ञासगत्तरतदारयिष्ठा सत्योमहस्वान् भवतो वरिष्ठाच्चात्पादमेवम् मनसा भोजन मृत्युमपयाहि विद्वान् तस्मान् यासमेषाम् तपसामतिरिक्तमाहुर्वसुरण्यो विभोरति प्राणे त्वमसि सन्धाता ब्रह्मन् त्वमसि विश्वकृत्ते जोदात्वमस्यग्निरसि त्वमसि सूर्यस्य द्युम्नोदात्वमसि चन्द्रमस उपयामगृहीतोऽसि ब्रह्मणे ओमित्यात्मानि इन्द्रियैतद्वै महोपनिषदम् देवानाम् य एवम् वेद ब्रह्मणो महिमानमाप्नोति तस्मात् ब्रह्मणो महिमानमित्युपनिषत् तस्यैवम् विदुषो यज्ञस्यात्मा यजमानश्रद्धामग्ने शरीरविद्मनुरोपेतिर्लोमानि वेदशिखाहृदययो भक्ताम आज्यम् मन्युः पशुस्तभोक्तिर्तमश्रमयिताक्षिणा वाग्भोता प्राणमुद्धाता चक्षुरध्वर्युर्मनो ब्रह्मा श्रोत्रमग्नेत्यावध्रियते सा दीक्षा तद्धविर्यद्विपदि तदस्य सोमपानै यत्र मते तदुपतदो यत्सञ्चरत्वपविशत्युत्तिष्ठते तथ प्रवर्यो जन्मखम् तदाहवनीयो याप्याहृतिराहुतिर्यदस्य विज्ञानम् तज्जुहोति यत्सायम् प्रातरत्ति तत्समिधै यत्प्रातम् मध्यम् दिनगुम् सायम् कदानि सवनानि ये अहोरात्रे ते दर्शपूर्णमासौ येऽर्धमादाश्च मासास्तते चातुर्मास्यानि ऋतवस्ते पशुबन्धाये संवत्सराश्च परिवत्सराश्च ते हर्गणाः सर्ववेदसंवा
एतत्सत्रय्यन्मरणम् तदवभृत एतद्वैरापर्यमग्निहोत्रगुम् सत्रय्य एवम् विद्वानुदगयने प्रमेयते देवानामेव महिमानम् गत्वा नित्यस्य सायुज्यम् गच्छत्यथयो दक्षिणे प्रमेयते पितॄणामेव महिमानम् गत्वा चन्द्रमसः सायुज्यगुम् सलोकतामाप्नोत्येतौ वै चन्द्रमसोर्महिमानो ब्राह्मणो विद्वानभिदयति तस्मात् ब्रह्मणो महिमानमाप्नोति तस्मात् ब्रह्मणो महिमानम् सहनाववतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः